त्रिपुरसुन्दरै नमः हृदयदेव्यै नमः शिरोदेव्यै नमः शिखादेव्यै नमः कवचदेव्यै नमः नेत्रदेव्यै नमः अस्त्रदेव्यै नमः कामेश्वरै नमः भगमालिन्यै नमः नित्यक्लिन्नायै नमः वेरुण्डायै नमः वह्निवासिन्यै नमः महावज्रेश्वर्यै नमः शिवदूत्यै नमः त्वरितायै नमः कुलसुन्दरै नमः नित्यै नमः नीलपताकायै नमः विजयायै नमः सर्वमङ्गलायै नमः ज्वालामालिन्यै नमः छिद्रायै नमः महानित्यायै नमः परमेश्वर्यै नमः मित्रेसमयै नमः षष्ठीसमयै नमः उड्डीसमयै नमः चर्यानाथमयै नमः लोपामुद्रामयै नमः अगस्त्यमयै नमः कालतापमयै नमः धर्माचारमयै नमः मुक्तेश्वरीश्वरै नमः दीपकलानाथमयै नमः विष्णुदेवमयै नमः प्रभाकरदेवमयै नमः तेजोदेवमयै नमः मनोजदेवमयै नमः कल्याणदेवमयै नमः वासुदेवमयै नमः रत्नदेवमयै नमः श्रीरामानन्दमयै नमः अणिमासिद्धये नमः लघिमासिद्धये नमः गरिमासिद्धये नमः महिमासिद्धये नमः ईसित्वसिद्धये नमः वसित्वसिद्धये नमः प्राकाम्यसिद्धये नमः भुक्तिसिद्धये नमः इच्छासिद्धये नमः प्राप्तिसिद्धये नमः सर्वकामस्थितये सिद्धये नमः ब्राह्मणे नमः महाश्वर्यै नमः कौमार्यै नमः वैष्णव्यै नमः वाराह्यै नमः माहेन्द्रै नमः चामुण्डायै नमः महालक्ष्म्यै नमः सर्वसंक्षोभिन्यै नमः सर्वविद्यान्यै नमः सर्वाकर्षिण्यै नमः सर्ववसङ्कर्यै नमः सर्वोन्मादिन्यै नमः सर्वमहापुरुषाय नमः सर्वखेचर्यै नमः सर्वबीजायै नमः सर्वयोन्यै नमः सर्वत्रिकण्डायै नमः त्रैलोक्यचक्रस्वामिन्यै नमः प्रकटयोगिन्यै नमः कामाकर्षिण्यै नमः बुद्ध्याकर्षिण्यै नमः अहङ्काकर्षिण्यै नमः शब्दाकर्षिण्यै नमः स्पर्शाकर्षिण्यै नमः रूपाकर्षिण्यै नमः रसाकर्षिण्यै नमः गन्धाकर्षिण्यै नमः चित्ताकर्षिण्यै नमः धैर्याकर्षिण्यै नमः स्मृत्याकर्षिण्यै नमः नामाकर्षिण्यै नमः बीजाकर्षिण्यै नमः आत्माकर्षिण्यै नमः अमृताकर्षिण्यै नमः शरीराकर्षिण्यै नमः सर्वशापपूरितचक्रस्वामिने नमः गुप्तयोगिन्यै नमः अनङ्गकुसुमाय नमः अनङ्गमेखलाय नमः अनङ्गमदनाय नमः अनङ्गमदनातुराय नमः अनङ्गरेखाय नमः अनङ्गवेगिन्यै नमः अनङ्गुसाय नमः अनङ्गमालिन्यै नमः सर्वसंक्षोभणचक्रस्वामिने नमः चतुस्वामिन्यै नमः गुप्ततरयोगिन्यै नमः सर्वसंक्षोभिन्यै नमः सर्वविद्राविन्यै नमः सर्वाकर्षिण्यै नमः सर्वाह्लादिन्यै नमः सर्वसन्मोहिन्यै नमः सर्वस्तम्भिन्यै नमः सर्वजुम्बिन्यै नमः सर्ववसङ्करै नमः सर्वरञ्जिन्यै नमः सर्वोन्मन्दनै नमः सर्वार्थसाधिकाय नमः सर्वसम्पत्तिपूरिणे नमः सर्वमन्त्रमये नमः सर्वदन्तक्षेत्रे नमः सर्वसौभाग्यदायकचक्रस्वामिने नमः सर्वसंयोगिन्यै नमः सर्वसिद्धप्रदाय नमः सर्वप्रियङ्करै नमः सर्वमङ्गलकारिण्यै नमः सर्वदुःखविमोचने नमः सर्वमुक्तप्रसन्ने नमः सर्वविघ्ननिवारिण्यै नमः सर्वाङ्गसुन्दर्यै नमः सर्वसौभाग्यदायिन्यै नमः सर्वार्धकालचक्रस्वामिने नमः गुणोत्तीर्णयोगिन्यै नमः सर्वज्ञानयै नमः सर्वसत्यै नमः सर्वैश्वर्यप्रदायिन्यै नमः सर्वज्ञानमयै नमः सर्वव्याधिविनाशिने विनाशिने नमः सर्वाधारस्वरूपिणे नमः सर्वपापहरे नमः सर्वानन्दमये नमः सर्वरक्षास्वरूपिणे नमः सर्वेष्टफलप्रदाय नमः सर्वरक्षाकरस्वामिने नमः निगर्भयोगिन्यै नमः वसिन्यै नमः कामेश्वर्यै नमः मोदिन्यै नमः विमलाय नमः अरुणै नमः जैन्यै नमः सर्वेश्वर्यै नमः कौलिन्यै नमः सर्वरोगहरचक्रस्वामिने नमः रहस्ययोगिन्यै नमः माणिन्यै नमः चापिन्यै नमः पासिन्यै नमः अंकुशिने नमः महाराज्ञेश्वरै नमः महाजेश्वर्यै नमः महाभामालिने नमः सर्वसिद्धिप्रदस्वामिने नमः अतिरहस्ययोगिन्यै नमः श्री महाभट्टारिकाय नमः सर्वानंदमय चक्रस्वामिने नमः परापरहस्ययोगिन्यै नमः त्रिपुराय नमः त्रिपुरेश्यै नमः त्रिपुरसुन्दरै नमः त्रिपुरवासिन्यै नमः त्रिपुरास्यै नमः त्रिपुरमालिन्यै नमः त्रिपुरासिद्धे त्रिपुराम्बाय नमः
महात्रिपुरसुन्दर्यै नमः महामहेश्वर्यै नमः महामहाराज्ञै नमः महामहाशक्त्यै नमः महामहागुप्तै नमः महामहानन्दाय नमः महामहास्कन्धाय नमः महामहास्कन्ध्यै नमः महामहाशयाय नमः महामहाश्री महाचक्रसागर साम्राज्य नमस्ते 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 नमः श्री देवी खड्गमाला स्तोत्र समावली समाप्तः।